हरिः ओं सुप्रभातं नमांसि स्वस्ति सर्वेभ्यः। षड्विंशत्युत्तर-द्विसहस्रतमे अब्दे जान्वरी मासस्य 17 दिनाङ्कः कलियुगाब्दः 27-100 श्रीविश्वावसु नाम संवत्सरः उत्तरायणं हेमन्तऋतुः पौषः मासः सौरमानरीत्या मकरमासस्य 3 दिनं कृष्णपक्षः तिथिः चतुर्दशी वासरः स्थिरवासरः नक्षत्रं मूलं तदुपरि पूर्वाषाढा योगः व्याघातः करणं विष्टिः तदुपरि शकुनिः। कालस्वरूपस्य भगवतो नारायणस्य परमानुग्रहेण सर्वेषाम् उद्दिष्टकार्यसिद्धिर्भवतु। सर्वेषाम् आयुरारोग्यसौख्यमस्तु। आरब्धकर्माणि शुभपर्यवसायिनी भवन्तु। सत्सङ्गप्राप्तिरस्तु। सर्वे देशसेवासन्नद्धाः दीनानुकम्पायुक्ताः दानशीलाः धार्मिकाश्च सन्तु। शुभदिनम् इति गीर्वाणी।